प्राणः प्राणो ज्येष्ठा श्रेष्ठा प्रजापति हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमाक्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान् सुरेशः शरणं सर्वा विश्वरेता अजाभवः आह संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः ऋषा कविर्गमेयात्मा सर्वयोगविनिश्रितः वसुर्वसुमनः सत्यः समात्मा संहिता समः अमोघः पुण्डरीकाक्षो विश्वकर्मा विशाकृतिः रुद्रो बहुशिरः बभुर्विश्वयोनिषु जिश्रवः अमृतः सहस्रारुर्वरारोहो महातपः सर्वगः सर्वविद्भानुर्विश्वभक्षेनो जनार्दनः वेदो वेदगव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहश्चतुर्दंशश्चतुर्भुजः भाज्यशृणुर्भोजनं भोक्ता सहिष्णुर्जगदादितः अनघो विजयो विजेता विश्वयोनि पुनर्वसु उपेन्द्रो वामनः प्रांशुरमोघः सुचिर्चितः अति